कृष्णेन रजसा वर्तमानो निवेशयन्नामृतमितरञ्च हिरण्येन सवितारथेन देवो याति भुवनानि पश्यन्। ॐ आदित्यादि नवग्रहदेवताभ्यो नमः। ॐ ब्रह्मादि पंचदेवताभ्यो नमः। सब चढ़ा दीजिए। ध्यायामि, पूजयामि, पाद्यम, अर्घ्य, मुखे आचमनीयम, सर्वांगी स्नानं जलं समर्पयामि, वस्त्रम्, उपवस्त्रम्। ॐ सुजातो ज्योतिरा सहसर्ववरुधमा सदस्वः वासो अग्ने विश्वरूपकं संव्यवस विभावसोः। आचमनीयं जलं समर्पयामि। तिलक कर लीजिए। ॐ त्वां गन्धर्वाः स्वामिन्द्र स्वाम बृहस्पतिः त्वामोकरी सोमो राजा विद्वान् क्षमामुचत। अक्षतं समर्पयामि, पुष्पं समर्पयामि। भोग लगा दीजिए। ओम ओम नाभ्या।